ओम श्री गणेशाय नमः। अथ श्री सूर्य कवचम। श्री सूर्य उवाच सांब सांब महाबाहो शृणु मे कवचम शुभम त्रैलोक्य मंगलम नाम कवचम परमार्भुतम यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुम्कुमे रविवारे च साङ्क्रन्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवे त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमार्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम्
अष्टाक्षरो महामंत्रः सर्वाभीष्टफलप्रदः रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वहनि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधक श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामंत्रः सर्वाभीष्टफलप्रदः रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वहनि समायुक्तः तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते
तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूत प्रेत पिशाचास्त्र यक्ष गंधर्व राक्षसाः ब्रह्म राक्षस वेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधक श्रेष्ठः श्री सूर्यस्य प्रियो भवे त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्त तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोग शमन महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूत प्रेत पिशाचास्त्र यक्ष गंधर्व राक्षसाः ब्रह्म राक्षस वेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि ऊर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधक श्रेष्ठः श्री सूर्यस्य प्रियो भवे त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो
शृणु मे कवचम शुभम। त्रैलोक्य मंगलम नाम कवचम परमार्भुतम। यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम्। यद्धृत्वा च महादेवो गणानामधिपो भवेत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमन महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुम्कुमे। रविवारे च साङ्क्रन्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवे। त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम्। त्रैलोक्यमङ्गलं नाम कवचं परमार्भुतम्। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितम्। यद्धृत्वा च महादेवो गणानामधिपो भवेत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी।
चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः। शिवो वह्नि समायुक्तो वामाक्षी बिंदुभूषितः। एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं। श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे। रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः। धारयेत् साधक श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कंठे। सोऽपि सूर्यो न संशयः। इति ते कथितं सांब त्रैलोक्यमंगलाभिदं। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभम्। त्रैलोक्यमंगलं नाम कवचं परमाद्भुतम्। यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितम्। यद्धृत्वा च महादेवो गणानामधिपो भवेत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्नि समायुक्तः तो वामाक्षी बिंदुभूषितः। एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनं। त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः
ब्रह्म राक्षस वेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधक श्रेष्ठः श्री सूर्यस्य प्रियो भवे त्रिलोहमद्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्य मंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्य मंगलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधक श्रेष्ठः श्रीसूर्यस्य प्रियो भवे त्रिलोहमद्यगं कृत्वा धारये दक्षिणे करे शिखायामथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्य मंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्य मंगलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक्
फलं प्राप्नोति निश्चितं यद्रित्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छा चिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुम्कुमे रविवारे च साङ्क्रन्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तः
युक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोग शमन महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूत प्रेत पिशाचास्त्र यक्ष गंधर्व राक्षसाः ब्रह्म राक्षस वेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधक श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमाद्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वांछा चिंतामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोग शमन महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य
रोचना गुरु कुमकुमे रविवारे च सांक्रम्त्याम सप्तम्याम च विशेषतः धारयेत् साधक श्रेष्ठः श्री सूर्यस्य प्रियो भवे त्रिलोहमद्यगम कृत्वा धारये दक्षिणे करे शिखायाम अथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्य मंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमार्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामंत्रः सर्वतंत्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिंदुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंता मणि स्मृतः शीर्षादि पाद पर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादि रोग शमन महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरु कुमकुमे रविवारे च सांक्रम्त्याम सप्तम्याम च विशेषतः धारयेत् साधक श्रेष्ठः श्री सूर्यस्य प्रियो भवे त्रिलोहमद्यगम कृत्वा धारये दक्षिणे करे शिखायाम अथवा कंठे सोपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्य मंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमार्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत्
पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरीं चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुम्कुमे रविवारे च साङ्क्रन्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि साम्ब साम्ब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरीं चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः
श्री सूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मंत्रो वांछा चिंतामणि स्मृतः शीर्षादि पाद पर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादि रोग शमन महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूत प्रेत पिशाचास्त्र यक्ष गंधर्व राक्षसाः ब्रह्म राक्षस वेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्री सूर्यस्य प्रियो भवेत् त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमार्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वांछा चिंतामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्य विवर्धनं कुष्ठादिरोग शमन महाव्याधि विनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः
धारयेत् साधकः श्रेष्ठः श्री सूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायाम् अथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमार्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकं सूर्यो व्यानयद्वन्द मादित्यः कर्णयुग्मकं अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चंद्रबिंबं विंशदाद्यं पातु मे गुह्यदेशकं अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वांछा चिंतामणि स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसंध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुमकुमे रविवारे च सांक्रम्त्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायाम् अथवा कंठे सोऽपि सूर्यो न संशयः इति ते कथितं सांब त्रैलोक्यमंगलाभिदं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितं अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमंगलं नाम कवचं परमार्भुतं यज्ञात्वा मंत्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपो भवेत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः।
कवचस्य ऋषिर्ब्रह्मा छन्दो नुष्टुबुदाहृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्य मोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यानय द्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद् गुह्यतरो मन्त्रो वाञ्छाचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनोत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यं आरोग्ये बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते ततत सर्वं भवेत्तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य सङ्कीर्तनादपि भूर्जपत्रे समालिख्य रोचना गुरुकुम्कुमे रविवारे च साङ्क्रन्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणेकरे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि।